श्रीगणपतये नमः। श्रीगणपतिस्तोत्रम्। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत्। सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च तेनेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत्। सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च तेनेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या। त्वं ब्रह्म परमित्यपि कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो इयं महेश ते लीला पस्पर्श यतो मतिः त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते सत्त्वं कवीनां च कविर्देव आद्यो गणेश्वरः अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत् सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु श्रीविनाक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनेशिः प्रसीद कृपयोद्धरः प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति सत्त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो इयं महेश ते लीला पस्पर्श यतो मतिः त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते सत्त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत् सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु श्रीविनाक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनेशिः प्रसीद कृपयोद्धरः प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति सत्त्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो इयं महेश ते लीला पस्पर्श यतो मतिः त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते सत्त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत् सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु श्रीविनाक ते दृष्ट्या कोऽपि नूनं भवेत् कविः तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत्। सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनाक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत्। सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनाक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः कर्तुं स्तवं च तेनेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृण्वरभोक्तिवत्। सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृण्वरभोक्तिवत्। सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनायक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यते स्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापर ब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश। प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत् सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनाक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे। नमो गणपतये तुभ्यं ज्येष्ठश्रेष्ठाय ते नमः। स्मरणादस्य ते विघ्ना न तिष्ठन्ति कदाचन। देवानां चापि देवस्त्वं ज्येष्ठराज इति श्रुतः। त्यक्त्वा त्वामिह कः कार्यसिद्धिं गमिष्यति। सत्वं गणपतिः प्रीतो भव ब्रह्मादिपूजितः। चरणस्मरणात्तेऽपि ब्रह्माद्या यशस्विनः। परापरब्रह्मदाता सुराणां त्वं सुरो यतः। सन्मतिं देहि मे ब्रह्म पते ब्रह्म समीडितः। उक्तं हस्तिमुखश्रुत्या त्वं ब्रह्म परमित्यपि। कृतं वाहनमाखुस्ते कारणं त्वत्र वेदनो। इयं महेश ते लीला पस्पर्श यतो मतिः। त्वां न हेरम्ब कुत्रापि परतन्त्रत्वमीशते। सत्त्वं कवीनां च कविर्देव आद्यो गणेश्वरः। अरविन्दाक्षविद्येश प्रसन्नः प्रार्थनां शृणु। त्वमेकदन्तविघ्नेश देवशृणवरभोक्तिवत् सत्त्वकवीनां मध्य एव नैकाण्वंस कविं कुरु। श्रीविनाक ते दृष्ट्या कोऽपि नूनं भवेत् कविः। तं त्वामुमासुतं नौमि सन्मतिप्रदकामद। ममापराधः क्षन्तव्यो नतिभिः सम्प्रसीद मे। न नमस्य विधिं जाने त्वं प्रसीदाद्य केवलं। न मे श्रद्धा न मे भक्तिर्त्वदर्चनपद्धतिः। ज्ञाता वदान्यतेऽस्मीति ब्रुवे साधनवर्जितः। कर्तुं स्तवं च ते नेशिः प्रसीद कृपयोद्धरः। प्रणामं कुर्वेतोऽनेन सदानन्दप्रसीद मे।